ఓం లలితాదేవ్యై నమ లలితా సహస్రనామంలోని ఏడు నామాలు అతి ముఖ్యమైనవి ప్రతిరోజు తప్పకుండా చదవాల్సినవి విశేష ఫలితాలను ఇస్తాయి ఓం శ్రీమాత్రే నమ అన్నదాయ నమ నమః నమ सचामरमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामरमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः अन्नदायै नमः ॐ वसुदायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामररमावाणी. सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुदायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुदायै नमः ॐ सचामरमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः अन्नदायै नमः ॐ वसुदायै नमः ॐ सचामरमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः ॐ श्रीमात्रे नमः ॐ अन्नदायै नमः ॐ वसुधायै नमः ॐ सचामररमावाणी सव्यदक्षिणसेवितायै नमः ॐ कटाक्षकिङ्करीभूतकमलाकोटिसेवितायै नमः ॐ शिवशक्त्यैक्यरूपिण्यै नमः ॐ ललिताम्बिकायै नमः